श्री केशवाय नमः, नारायणाय नमः, माधवाय नमः, गोविंदाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अदोक्षजाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरे नमः, श्रीकृष्णाय नमः, श्रीमन्महागणाधिपतये नमः, इष्टदेवताभ्यो नमः, कुलदेवताभ्यो नमः, ग्रामदेवताभ्यो नमः, स्थानदेवताभ्यो नमः, वास्तुदेवताभ्यो नमः, आदित्यादि नवग्रहदेवताभ्यो नमः, सर्वेभ्यो देवेभ्यो नमः, सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः। सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः, लम्बोदरश्च विकटो विघ्ननाशो गणाधिपः, धूम्रकेतुर्गणार्धक्षो भालचन्द्रो गजाननः, द्वादशैतानि नामानि यः पठेत् शृणुयादपि, विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते, शुक्लाम्बरधरं देवं शशिवर्णचतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये, सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके, शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते, सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम्, येषां हृदि स्तो भगवान् मङ्गलाय तनो हरि, तदैव लग्नं सुदिनं तदैव ताराबलं चन्द्रबलं तदैव विद्याबलं दैवबलं तदैव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि, लाभस्तेषां जयस्तेषां कुतस्तेषां पराजय, येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः, विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान्, सरस्वती प्रणोम्याद्यो सर्वकार्यार्थसिद्धये, अभिस्पितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः, सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वेष्वारब्धकार्येषु त्रयस्त्रिभुवनेश्वराः, देवादिशन्तु न सिद्धिं ब्रह्मेशान् जनार्दनाः, श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणो द्वितीये परार्धे विष्णुपदे श्रीश्वेतवाराहकल्पे वैवस्वत मन्वन्तरे अष्टाविंशतितमे युगे युगचतुष्के कलियुगे कलिप्रथमचरणे अस्मिन् वर्तमानव्यावहारिके अमुकनाम संवत्सरे अमुकायने अमुकऋतौ अमुकमासे अमुकपक्षे अमुकतिथौ अमुकवासरे अमुकनक्षत्रे अमुकयोगे अमुककरणे अमुकराशिस्थिते चन्द्रे अमुकराशिस्थिते श्रीसूर्ये अमुकराशिस्थिते श्रीदेवगुरौ शेषेषु ग्रहेषु यथा यथो राशिस्थानानि स्थितेषु तत्सु एवं गुणविशेषण विशिष्टायां शुभपुण्यतिथौ अमुकगोत्रो उत्पन्नोऽहम् अमुकनामा अहं मम आत्मनः स्मृति श्रुति स्फुराणोक्तफलप्राप्त्यर्थम् अस्माकं सर्वेषां सह कुटुम्बानां सह परिवाराणां क्षेम स्थैर्य विजय अभय आयुः आरोग्य ऐश्वर्य समस्त अभ्युदय अर्थञ्च कल्पोक्त शुभ फल प्राप्त्यर्थं श्री परमेश्वर प्रीत्यर्थम् अमुक देवता पूजनं च करिष्ये, तदंगतया महागणपति पूजनं च करिष्ये,
कलशघण्टादीपपूजनं च करिष्ये। कलशस्य मुखे विष्णु कण्ठे रुद्रसमाश्रिताः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौ तु स्कागरा सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदो ह्यथर्वणाः अङ्गैश्च सहिताः सर्वे कलशन्तु समाश्रिताः अत्र गायत्री सावित्री शान्तिः पुष्टिकरी तथा आयान्तु देवपूजार्थं दूरितक्षयकारकाः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुकावेरी जलेऽस्मिन् सन्निधिं कुरुं कलशाय नमः सर्वोपचारार्थे गन्धाक्षतपुष्पं समर्पयामि आगमार्थं तु देवानां गमनार्थं तु रक्षसां कुर्वे घण्टारवं तत्र देवतावाहनलक्षणम् घण्टिकायै नमः सर्वोपचारार्थे गन्धाक्षतपुष्पं समर्पयामि भवदीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुरव्ययः आरोग्यं देहि पुत्रांश्च सर्वार्थांश्च प्रयच्छ मे दीपदेवताभ्यो नमः सर्वोपचारार्थे गन्धाक्षतपुष्पं समर्पयामि अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरशुचिः सर्वं शुचिः।